ఓం శ్రీ శ్రీ గణేశ స్తవని ఎవరైతే వింటారో వారికి కష్టాలు బాధలు దరిచేరవు ప్రతి పనిలోనూ ఆటంకాలు ఎదురైతే అవి తొలగిపోతాయి విజయం మీ సొంతమవుతుంది ఈ గణేశ స్తవాన్ని విన్నా చదివినా శత్రునాశనం అవుతుంది ఈ గణేష స్తవహ స్తోత్రాన్ని ఎవరైతే భక్తి శ్రద్ధలతో పఠించిన వారికి కోరిన కోరిక నెరవేరుతుంది బ్రహ్మ విష్ణు మహేషు అజం నిర్వికల్పం నిరాకారమేకం నిరానందమద్వైతమానందపూర్ణం పరం నిర్గుణం నిర్విశేషం నిరీహం परब्रह्मरूपं गणेशं भजेमा गुणातीतमाध्यं चिदानन्दरूपं चिदाभासकं सर्वगं ज्ञानगम्यम् मुनिध्येयमाकाशरूपं परेशं परब्रह्मरूपं गणेशं भजेमा जयत्कारणं कारणज्ञानरूपम् सुरादिं सुखाधिं युगाधिं गणेशम् जयद्व्यापिनं विश्ववन्द्यं सुरेशम् परब्रह्मरूपं गणेशं भजेम रजो यो गतो ब्रह्मरूपं श्रुतेज्ञम् सदा कार्यसक्तं हृदाचिन्त्यरूपम् जगत्कारकं सर्वविद्यानिधानं परब्रह्मरूपं गणेशं नतास्मः। सदा सत्त्वयोगं मुदा क्रीडमानम् तं जगत्पालयन्तम् अनेकावतारं निजज्ञानहरं सदा विष्णुरूपम् गणेशम् नमामः तमो योगिनम् रुद्ररूपम् त्रिनेत्रम् जगद्धारकम् तारकम् ज्ञानहेतुम् अनेकागमे स्वम् जनम् बोधयन्तम् सदा गणेशं नमामः तमस्तोमहरं ज्ञानज्ञानाहरं त्रयीवेदसारं परब्रह्मपारम् मुनिज्ञानकारं विदूरे विकारं सदा ब्रह्मरूपं गणेशं नमामः निजैरोषदिस्तर्पयन्तम् खरोध्यै सरोघान् कलाभिः सुधाविणीभिः दिनेषां शुसन्तापहरम् द्विजेशम् शशङ्कास्वरूपम् गणेशम् न गणेशं प्रकाशस्वरूपम् प्रकाशस्वरूपं नभो वायुरूपम् विकारादिहेतुं कलाकालभूतम् अनेकाक्रियानेकशैक्तिस्वरूपं सदा शैक्तिरूपं गणेशं नमामः प्रधाना स्वरूपं महतत्वरूपं धरावारिरूपं दिगीशादिरूपम् असत्सत्स्वरूपम् जगद्धेतु भूतम् सदा विश्वरूपं गणेशं नता स्मः स्वदीये मनस्तापयेधम् गृयुग्मे जनो विघ्नसङ्घन्न पीडां लभेता लसत्सूर्यबिम्बे विशाले स्थितोऽयम् जनोद्वान्तपीडां कथं वा लभेता वयं भ्रामिता सर्वदा ज्ञानयोग दलप्ता तवाङ्घ्रिम् बहून् वर्षपूगान् इदानीमवाप्तास्तव प्रसादात् प्रपन्नान् सदा पाहि विश्वम्भराध्या गणेश उवाच इदं यः पटे प्राप्तरुत्ताया धीमान् त्रिसन्ध्यं सदा भक्तियुक्तो विशुद्धः सुपुत्रान् श्रियं सर्वकामान् लभेता परब्रह्मरूपो भवेदं तकाले इति गणेशपुराणे उपासनाखण्डे త్రయోదశోధ్యాయి శ్రీ స్థవ సంపూర్ణం నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి